ॐ श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं ॐ देवदेव महादेव करुणाकर देवदेवमहादेवत्रिकालग्नमहेश्वर करुणाकरदेवेशभक्तानुग्रहकारका अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वत ईश्वर उवाच साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रनाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदम् राजवस्य करं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निदीनां नित्यदायकं समस्तदेवसंसेव्यम् आनीमाजष्टसिद्धिदं किमत्र बहुनो तेन देवी प्रत्यक्षदायकं तव प्रीत्या जवक्ष्यामि समाहितमनाशृणु महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तम् त्यक्तिस्तु भुवनेश्वरी वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैः भूषिता भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेविताम् पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्तं सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरां सुगन्धमार्यशोभे भगवति हरिवल्लभे मनोग्ने त्रिभुवनभूतिकरिप्रसीद मह्यं प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदाम् श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दितिं दीप्तां वसुधां वसुधारणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां अनगां ह वल्लभाम् अशोकाममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयाम् करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममूलाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलां आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्ताम् शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हनीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैनसौम्यां शुभप्रदां नृपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदाम् सुभां हिरण्यप्राकारं समुद्रतनयां जयां नमामि मङ्गलादेवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणं समाश्रितां दारिद्र्यध्वंसिनीं देवीं, देवीं सर्वोपद्रववाणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमाता क्षीरोदजे कमलकोमलगर्भगौ प्रसीद सततं नमतां शरण्ये त्रिकालं यो जपेत् विद्वान्षण्मासं विजितेन्द्रियदारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत्य यत्नत देवी नाम पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रत भृगुवारे शतं धीमान् पटे अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्ब परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रत भुक्त्वा तु विपुलान् भोगान् अन्ते सायुज्यमाप्नुयात् प्रातःकाले पटेन्नित्यं सर्वदुःखोपशान्तये पटंस्तु चिन्तयेद्देवीं सर्वाभरणभूषिताम् इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्